ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीमद्भगवद्गीता शांकर भाष्यम दशमोऽध्यायः। सप्तमे अध्याये भगवतः तत्त्वं विभूतयः च प्रकाशिताः। नवमे च अथ इदानीं येषु येषु भावेषु चिन्त्यः भगवान् ते ते भावाः वक्तव्याः। तत्त्वं च भगवतः वक्तव्यम् उक्तम् अपि। दुर्विज्ञेयत्वात् इति अतः श्री भगवान् उवाच। श्री भगवान् उवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्याम्यहितकाम्यया। भूय भूयः एव भूयः पुनः हे महाबाहो शृणु मे मदीयं परमं प्रकृष्टं निरतिशय वस्तुनः प्रकाशकं वचः वाक्यं यत् परमं ते तुभ्यं प्रीयमाणाय मत् वचनात् प्रीयसे त्वम् अतीव अमृतम् इव पिबन् ततः वक्ष्यामि हितकाम्यया हित इच्छया। किम अर्थम अहम वक्ष्यामि इति। अतः आह न मे विदुस्सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः। न मे विदुः न जानन्ति सुरगणाः ब्रह्मादयः ब्रह्मा आदयः किन्ते न विदुः मम प्रभवं प्रभावं प्रभु शक्ति अतिशयम् अथवा प्रभवं प्रभवनम् उत्पत्तिम् न अपि महर्षयः भृगु आदयः विदुः। कस्मात् ते न विदुः इति उच्यते। अहम् आदिः कारणं हि यस्मात् देवानां महर्षिणां च सर्वशः सर्वप्रकारैः किञ्च यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्तेषु सर्वपापैः प्रमुच्यते। अह यः माम् अजम् अनादिञ्च यस्मात् अहम् आदिः देवानां महर्षिणां च न मम अन्यः आदिः विद्यते अतः अहम् अजः अनादिः च। अनादित्वम् अजत्वे हेतुः तं माम् अजम् अनादिञ्च यः वेत्ति विजानाति लोकमहेश्वरं लोकानां महान्तम् ईश्वरं तुरीयम् अज्ञानतत्कार्यवर्जितम् असम्मूढः सम्मोहवर्जितः सः मर्तेषु मनुष्येषु सर्वपापैः सर्वैः पापैः मतिपूर्व अमतिपूर्वकृतैः प्रमुच्यते प्रमोक्ष्यते। इतः च महेश्वरः लोकानां बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च। बुद्धिः अन्तः अन्तःकरणस्य
सूक्ष्म आदि अर्थ अवबोधन सामर्थ्यम तद्वन्तं बुद्धिमान् इति हि वदन्ति। ज्ञानम् आत्मा आदि पद अर्थानाम् अवबोधः असम्मोहः प्रति उत्पन्नेषु बोद्धव्येषु विवेकपूर्विका प्रवृत्तिः। क्षमा आकृष्टस्य ताडितस्य वा अविकृतचित्तता। सत्यं यथा दृष्टस्य यथा श्रुतस्य च आत्म अनुभवस्य परबुद्धि संक्रान्तये तथा एव उच्चार्यमाणा वाक् सत्यम् उच्यते। दमः बाह्य इन्द्रिय उपशमः। शमः अंतःकरणस्य उपशमः। सुखम् आह्लादः। दुःखं सन्तापः। भव उद्भवः। अभावः तद् विपर्ययः। भयं च त्रासः। अभयम् एव च तद् विपरीतम्। अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। अहिंसा अपीडा प्राणिनां। समता समचित्तता। तुष्टिः संतोषः। पर्याप्त बुद्धिः लाभेषु। तपः इंद्रिय संयम पूर्वकं शरीरपीडनं। दानं यथा शक्ति सविभागः। यशः धर्म निमित्ता कीर्तिः। अयशः तु अधर्म निमित्ता अकीर्तिः। भवन्ति भावाः यथोक्ताः बुद्धि आदयः भूतानां प्राणिनां मत्तः एव ईश्वरात् पृथक् विधाः नानाविधाः स्वकर्म अनुरूपेण। किंच महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मनसा जाताः येषां लोक इमाः प्रजाः। महर्षयः सप्त भृगु आदयः पूर्वे अतीतकालसम्बन्धिनः चत्वारः मनवः तथा सावर्णाः इति प्रसिद्धाः। ते च मद्भावाः मद्गतभावनाः वैष्णवेण सामर्थ्येन उपेताः मानसाः मनसः एव उत्पादिताः मया जाताः उत्पन्नाः। येषां मनूनां महर्षिणां च सृष्टिः लोके इमाः स्थावरजङ्गमलक्षणाः प्रजाः। एतां विभूतिं योगञ्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। एतां यथोक्तां विभूतिं विस्तारं योगं च युक्तिं च आत्मनः घटनम् अथवा योग ऐश्वर्य सामर्थ्य सर्वज्ञत्व योगजं योगः उच्यते। मम मदीयं योगं यः वेत्ति तत्त्वतः तत्त्वेन यथावत् इति एतत् सः अविकम्पेन अप्रचलितेन योगेन सम्यक् दर्शनस्थैर्यलक्षणेन युज्यते सम्बध्यते। न अत्र संशयः न अस्मिन् अर्थे संशयः अस्ति। कीदृशेन अविकम्पेन योगेन युज्यते इति उच्यते। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः। अहं परं ब्रह्म वासुदेव आख्यं सर्वस्य जगतः प्रभवः उत्पत्तिः मत्तः एव स्थितिनाशक्रियाफल उपभोगलक्षणं विक्रियारूपं
सर्वं जगत् प्रवर्तते इति एवं मत्वा भजन्ते सेवन्ते मां बुधाः अवगतपरमार्थतत्त्वाः भावसमन्विताः भावः भावना परमार्थतत्त्व अभिनिवेशः तेन समन्विताः संयुक्ताः इति अर्थः। किंच मच्चित्ता मद्गतः गतप्राणाः बोधयन्तः परस्परम् कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। मच्चित्ताः मयि चित्तम् येषां ते मच्चित्ताः मद्गतप्राणाः मां गताः प्राणाः गताः प्राप्ताः चक्षु आदयः प्राणाः येषां ते मद्गतप्राणाः मयि उपसंहृतकरणाः इति अर्थः। अथवा मद्गतप्राणाः मद्गतजीवनाः इति एतत्। बोधयन्तः अवगमयन्तः परस्परम् अन्योन्यं कथयन्तः च ज्ञानबलवीर्य आदिधर्मैः विशिष्टं मां तुष्यन्ति च परितोषम् उपयान्ति च रमन्ति च रतिं च प्राप्नुवन्ति प्रियसङ्गति एव ये यथोक्तैः प्रकारैः भजन्ते मां भक्ताः सन्तः तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषां सततयुक्तानां नित्य अभियुक्तानां निवृत्त सर्वबाह्य ऐषणानां भजतां सेवमानानां किम् अर्थित्व आदिना कारणेन न इति आह प्रीतिपूर्वकं प्रीतिः स्नेहः तत्पूर्वकं मां भजताम् इति अर्थः। ददामि प्रयच्छामि बुद्धियोगं बुद्धिः सम्यक् दर्शनं मत्तत्त्वं मत्तत्त्वविषयं तेन योगः बुद्धियोगः। तं बुद्धियोगं येन बुद्धियोगेन सम्यक् दर्शनलक्षणेन मां परमेश्वरम् आत्मभूतम् आत्मत्वेन उपयान्ति प्रतिपद्यन्ते के ते ये मच्चित्तत्व आदिप्रकारैः मां भजन्ते। किमर्थम् कस्य वा त्वत्प्राप्तिप्रतिबन्धहेतोः नाशकं बुद्धियोगं तेषां त्वद्भक्तानां ददासि इति अपेक्षायाम् आह। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। तेषाम् एव कथन्नु नाम श्रेयः स्यात् इति अनुकंप अर्थ दया हेतोः अहम् अज्ञानजम् अविवेकतः जातं मिथ्या प्रत्यय लक्षणं मोह अंधकारं तमः नाशयामि। आत्मभावस्थः आत्मनः भावः अंतःकरण आशयः तस्मिन् एव स्थितः सन् ज्ञानदीपेन विवेक प्रत्यय रूपेण भक्ति प्रसाद स्नेह विषिक्तेन मद्भावना अभिनिवेश वात ईरितेन ब्रह्मचर्य आदि साधन संस्कारवत् प्रज्ञा आवर्तिना विरक्त अंतःकरण आधारेण विषय व्यापृत चित्तराग द्वेष अकुलिशित अकलुषित निवात अपवरकस्थेन नित्य प्रवृत्त एकाग्र ध्यान जनित सम्यक दर्शन भास्वता ज्ञानदीपेन इति अर्थः। यथोक्तां भगवतः विभूतिं योगं च श्रुत्वा
अर्जुनः उवाच अर्जुन उवाच परं ब्रह्म परं धामं पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् परं ब्रह्म परमात्मा परं धाम परं तेजः पवित्रं पावनं परमं प्रकृष्टं भवान् पुरु पुरुषं शाश्वतं पुरुषं शाश्वतं नित्यं दिव्यं दिवि भवम् आदिदेव सर्वदेवानाम् आदौ भव आदिदेवम् अजं विभुं विभवनशीलम् ईदृशः आहुस्त्वामृषयः सर्वे देवर्षिर्नारदस्तथा हसितो देवलो व्यासः स्वयं चैव ब्रवीषि मे आहुः कथयन्ति त्वां ऋषयः वसिष्ठ आदयः सर्वे देव ऋषिः नारदः तथा असितः देवलः अपि एवम् एव आह व्यासः च स्वयं च एव त्वं च ब्रवीषि मे सर्वमेतद्धृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवाः सर्वम् एतत् यथोक्तं ऋषिभिः त्वया च एतत् ऋतं सत्यम् एव मन्ये यत् मां प्रति वदसि भाषसे हे केशव न हि ते तव भगवन् व्यक्तिं प्रभवं विदुः न देवाः न दानवाः यतः त्वं देव आदीनाम् आदि त्वं देव आदीनाम् आदिः अतः स्वयमेवात्मनात्मानं वेत्थ त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते स्वयं एव आत्मना आत्मानं वेत्थ जानासि त्वं निरतिशय ज्ञान ऐश्वर्य बल आदि शक्तिमन्तम् ईश्वरं पुरुषोत्तमं भूतानि भावयति इति भूतभावनः हे भूतभावनः भूतेशः भूतानाम् ईशितः हे देवदेव जगत्पते वक्तुर्मर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वं व्याप्य तिष्ठसि अक्तुं कथयितुम् अर्हसि अशेषेण दिव्याः हि आत्मविभूतयः आत्मनः विभूतयः याः ताः वक्तुम् अर्हसि याभिः विभूतिभिः आत्मनः माहात्म्यं विस्तरैः इमान् लोकान् त्वं व्याप्य तिष्ठसि कथं कथं विद्यामहं योगी त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया कथं विद्यां विजानीयाम् अहं हे योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु वस्तुषु चिन्त्यः असि ध्येयः असि भगवन् मया विस्तरेणात्मनो योगम् विभूतिं च जनार्दन यः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् विस्तरेण आत्मनः योगं योग ऐश्वर्य शक्ति विशेषं विभूतिं च विस्तरं ध्येय पदार्थानां हे जनार्दन अर्धते अर्धतेः गतिः कर्मणः रूपम् असुराणां देव प्रतिपक्षभूतानां जनानां नरक आदि गमयितृत्वात् जनार्दनः अभ्युदय निःश्रेयस पुरुषार्थ प्रयोजनं सर्वैः
जनैः याच्यते इति वा। भूयः पूर्वम् उक्तम् अपि कथय। तृप्तिः परितोषः हि यस्मात् न अस्ति मे मम शृण्वतः। त्वन्मुखनिःसृतवाक्यं तं श्रीभगवानुवाच। अन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः। प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। अन्त इदानीं ते तव दिव्याः दिवि भवाः आत्मविभूतयः आत्मनः मम विभूतयः याः ताः कथयिष्यामि इति। एतत् प्राधान्यतः यत्र यत्र प्रधाना या या विभूतिः तां तां प्रधानां प्राधान्यतः कथयिष्यामि अहं कुरु श्रेष्ठ। अशेषतः तु वर्षशतेन अपि न शक्या वक्तुम्। यतः न अस्ति अन्तः विस्तरस्य मे मम विभूतीनाम् इति अर्थः। तत्र प्रथमम् एव तावत् शृणु। अहमात्मा गुडाकेश सर्वभूताशयस्थितः। अहमादिश्च मध्यं च भूतानामन्तमिमन्त एव च। अहम् आत्मा प्रत्यगात्मा गुडाकेश गुडाका निद्रा तस्या ईशः गुडाकेशः। चित निद्रः इति अर्थः। घनकेशः इति वा। सर्वभूत आशय स्थितः सर्वेषां भूतानाम् आशये अन्तर्हृदि स्थितः अहम् आत्मा प्रत्यगात्मा नित्यं ध्येयः। तत् अशक्तेन च उत्तरेषु भावेषु चिन्त्यः अहम्। यस्मात् अहम् एव आदिः भूतानां कारणं तथा मध्यं च स्थितिः अन्तः प्रलयः च। एवं च हेयः अहम् आदित्यानामहं विष्णु आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुत्तामस्मि नक्षत्राणामहं शशि। आदित्यानां द्वादशानां विष्णुः नाम आदित्यः। ज्योतिषां रविः प्रकाशयितॄणाम् अंशुमान् रश्मिमान्। मरीचिः नाम मरुतां मरुतदेवताभेदानाम् अस्मि। नक्षत्राणाम् अहं शशि चन्द्रमाः। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः। इन्द्राणां मनश् इन्द्रा इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना। वेदानां मध्ये सामवेदः अस्मि। देवानां रुद्र आदित्य आदीनां वासवः इन्द्रः अस्मि। इन्द्रियाणाम् एकादशानां चक्षुः आदीनां मनः च अस्मि। संकल्प विकल्प आत्मकं मनः च अस्मि। भूतानाम् अस्मि चेतना। कार्यकरणसंघाते नित्या आभिव्यक्ता बुद्धिवृत्तिः चेतना। रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसाम्। वसूनां पावकश्चास्मि मेरुशिखरिणामहम्। रुद्राणाम् एकादशानां शङ्करः च अस्मि। वित्तेशः कुबेरः यक्षरक्षसां यक्षाणां रक्षसां च। वसूनाम् अष्टानां पावकः च अस्मि अग्निः। मेरुः शिखरिणां शिखरवताम् अहम्। पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम्। सेनानीनामहं स्कन्दः
सरसामस्मि सागर पुरोधसां च राजपुरोहितानां हि मुख्यं प्रधानं मां विद्धि हे पार्थ बृहस्पतिम् सह हि इन्द्रस्य इति मुख्यः स्यात् पुरोधाः सेनानीनां सेनापतीनाम् अहं स्कन्दः देवसेनापतिः सरसां यानि देवखा देवखातानि देवताख्यातानि सरांसि तेषां नो सरसां यानि देवखातानि सरांसि तेषां सरसां सागरः अस्मि भवामि महर्षीणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः महर्षिणां भृगुः अहं गिरां वाचां पदलक्षणानाम् एकम् अक्षरम् ओङ्कारः अस्मि यज्ञानां जपयज्ञः अस्मि स्थावराणां स्थितिमतां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः अश्वत्थः सर्ववृक्षाणां देव ऋषीणां च नारदः देवाः एव सन्तः ऋषित्वं प्राप्ताः मन्त्रदर्शित्वात् ते देव ऋषयः तेषां नारदः अस्मि गन्धर्वाणां चित्ररथः नाम गन्धर्वः अस्मि सिद्धानां जन्मनः एव धर्मज्ञानवैराग्य ऐश्वर्य अतिशयं प्राप्तानां कपिलः मुनिः उच्चैश्रवसमश्वाणां विद्धि विद्धिमामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् उच्चैः उच्चैश्रवसम् अश्वानाम् उच्चैः श्रवाः नाम अश्वराजः तं मां विद्धि विजानीहि अमृत उद्भवम् अमृत निमित्त मथन उद्भवम् ऐरावतम् इरावत्याः अपत्यम् गजेन्द्राणां हस्ति ईश्वराणां तं मां विद्धि इति अनुवर्तते नराणां च मनुष्याणां नर अधिपं राजानं मां विद्धि जानीहि अयुधानामहं वज्रं धेनुनामस्मि कामधुक् रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः आयुधानाम् अहं वज्रं दधीचि अस्थि संभवम् धेनूनां दोग्री दोग्ध्रीणाम् अस्मि कामधुक् वसिष्ठस्य सर्वकामानां दोग्ध्री सामान्या वा कामधुक् प्रजनः प्रजनयिता अस्मि कन्दर्पः कामः सर्पाणां सर्पभेदानाम् अस्मि वासुकिः सर्पराजः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहम् अनन्तः च अस्मि नागानां नागविशेषाणां नागराजः च अस्मि वरुणः यादसाम् अहम् अब देवतानां राजा अहम् पितॄणाम् अर्यमा नाम पितृराजः च अस्मि यमः संयमतां संयमनं कुर्वताम् अहम् प्रह्लादश्चास्मि दैत्यानां कालः
कलयतामहम् मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणाम् प्रह्लादः नाम च अस्मि दैत्यानां दिति वंशानां कालः कलयतां कलनं गणनं कुर्वताम् अहम् मृगाणां च मृग इन्द्रः सिंहः व्याघ्रः वा अहम् वैनतेयः च गुरुत्मा गुरुत् गुरुत्मान् गुरुत्मान् विनतासुतः पक्षिणां पतत्रिणां पवनः पवतामस्मि रामः शस्त्रभृतामहं झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी पवनः वायुः पवतां पावयितॄणाम् अस्मि रामः शस्त्रभृताम् अहं शस्त्राणां धारयितॄणां दाशरथिः रामः अहम् जषाणां मत्स्य आदीनां मकरः नाम जातिविशेषः अहम् स्रोतसां स्रवन्तीनाम् अहम् अस्मि जाह्नवी गङ्गा सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् सर्गाणां सृष्टीनाम् आदिः अन्तः च मध्यं च एव अहम् उत्पत्तिस्थितिलयाः अहम् अर्जुन भूतानां जीव अधिष्ठितानाम् एव आदिः अन्तः च इत्यादि उक्तम् उपक्रमे इह तु सर्वस्य एव सर्गमात्रस्य इति विशेषः अध्यात्मविद्याविद्यानां मोक्ष अर्थत्वात् प्रधानम् अस्मि वादः अर्थ निर्णय हेतुत्वात् प्रवदतां प्रधानम् अतः सः अहम् अस्मि प्रवक्तृद्वारेण वदनभेदानाम् एव वादजल्पवितण्डानाम् इह ग्रहणं प्रवदताम् इति अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालः धाताहं विश्वतो मुखः अक्षराणां वर्णानाम् अकारः वर्णः अस्मि द्वन्द्वः समासः अस्मि सामासिकस्य च समाससमूहस्य किं च अहम् एव अक्षयः अक्षीणः कालः प्रसिद्धः क्षण आदि आख्यः अथवा परमेश्वरः कालस्य अपि कालः अस्मि धाता अहं कर्मफलस्य विधाता सर्वजगतः विश्वतोः मुखः सर्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तेः श्रीर्वाक्च नारीणाम् स्मृतिर्मेधा धृतिः क्षमा मृत्युः द्विविधः धन आदिहरः प्राणहरः च तत्र यः प्राणहरः सः सर्वहरः उच्यते सः अहम् इति अर्थः अथवा परः ईश्वरः प्रलये सर्वहरणात् सर्वहरः सः अहम् उद्भवः उत्कर्षः अभ्युदयः तत्प्राप्तिहेतुः च अहम् केषां भविष्यतां भावी कल्याणानाम् उत्कर्ष प्राप्तियोग्यानाम् इति अर्थः कीर्तिः श्रीः वाक्च नारीणां स्मृतिः मेधा धृतिः क्षमा इति एताः उत्तमाः स्त्रीणाम् अहम् अस्मि
यासाम् आभासमात्रसम्बन्धेन अपि लोकः कृतार्थम् आत्मानं मन्यते। बृहत्साम तथा साम्नां गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः। बृहत्साम तथा साम्नां प्रधानम् अस्मि। गायत्री छन्दसाम् अहं गायत्री आदि छन्दः विशिष्टानां ऋचां गायत्री ऋक् अहम् अस्मि इति अर्थः। मासानां मार्गशीर्षः अहम् ऋतूनां कुसुमाकरः वसन्तः। द्यूतं चलयतामस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामहम्। द्यूतम् अक्षदेवेन आदिलक्षणं छलयतां छलस्य कर्तॄणाम् अस्मि। तेजस्विनां तेजः अहम् जयः अस्मि जेतॄणां व्यवसायः अस्मि व्यवसायिनां सत्वं सत्त्ववतां सात्विकानाम् अहम्। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः। वृष्णीनां यादवानां वासुदेवः अस्मि अयम् एव अहं त्वत्सखः। पाण्डवानां धनञ्जयः त्वम् एव। मुनीनां मननशीलानां सर्वपद अर्थज्ञानिनाम् अपि अहं व्यासः। कवीनां क्रान्तदर्शिनाम् उशना कविः अस्मि। दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानाम् ज्ञानं ज्ञानवतामहम्। दण्डः दमयतां दमयितॄणाम् अस्मि अदा अदान्तानां दमनकारणं। नीतिः अस्मि जिगीषतां जेतुम् इच्छताम्। मौनं च एव अस्मि गुह्यानां गो गोप्याणां ज्ञानं ज्ञानवताम् अहम्। यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचरम्। यच्च अपि सर्वभूतानां बीजं प्ररोहकारणं तत् अहम् अर्जुन। प्रकरण उपसंहार अर्थं विभूति संक्षेपम् आह। न तत् अस्ति भूतं चर अचरं चरम अचरं वा मया विना यत् स्यात् भवेत्। मया अपकृष्टं परित्यक्तं निरात्मकं शून्यं हि तत् स्यात्। अतः मत् आत्मकं सर्वम् इति अर्थः। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप। एष तूद्देशतः प्रोक्तः सर्वभूतेर्विस्तरो मया। न अन्तः अस्ति मम दिव्यानां विभूतीनां विस्तराणां परन्तप। न हि ईश्वरस्य सर्व आत्मनः दिव्यानां विभूतीनां इयत्ता शक्या वक्तुं ज्ञातुं वा केनचित्। एषः तु उद्देशतः एव एकदेशेन प्रोक्तः विभूतेः विस्तरः मया। यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा
तदेवावगच्छत्वं मम तेजोंश संभवम् यत् यत् लोके विभूतियुक्तं सत्वं वस्तु श्रीमत् श्रीमत् ऊर्जितम् एव वा श्रीः लक्ष्मीः तयाः तया सहितं तया तया सहितम् उत्साह उपेतं वा तत्तद् एव अवगच्छ त्वं जानीहि मम ईश्वरस्य तेजः अंशः संभवम् तेजसः अंशः एकदेशः संभवः यस्य तत् तेजोंश संभवम् इति अवगच्छ त्वम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेण स्थितो जगत् अथवा बहुना एतेन एवम् आदिना किं ज्ञातेन तव अर्जुन स्यात् स अवशेषेण अशेषतः त्वम् उच्यमानम् अर्थं शृणु विष्टभ्य विशेषतः स्तम्भनं दृढं कृत्वा इदं कृत्स्नं जगत् एक अंशेन एक अवयवेन एकपादेन सर्वभूतस्वरूपेण इति एतत् तथा च मन्त्रवर्णः पादः अस्य विश्वा भूतानि इति स्थितः अहम् इति ओम तत्सत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगः नाम दशमः अध्यायः इति श्रीमत्परमहंसपरिव्राजक आचार्य पूज्यपाद श्री शंकर भगवता कृतौ श्रीमद्भगवद्गीता भाष्ये विभूतियोगः नाम दशमोऽध्यायः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः